छन्दागुंस्य जगिरे तस्माद्यजोस्तस्मादजायतं तस्माद्स्वादजायन्त जेके चोभयागतः गावोह जगिरे तस्माज्जाता अजावयः तं यज्ञं बर्हिः प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यारिभयश्च यतपूर्वः यदनुकल्पयन्न मुखं किमश्यासि किं बाहुं किमूर्वमादापुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः पुरुषस्य वश्यं पद्भ्यामो अजात् चन्द्रमानसो जातश्चक्रोः सूर्यो अजायत श्रोत्रावायुश्च प्राणश्च मुखात् अग्निरजायत नाभ्यामासीदन्तरिक्षगुंशिष्णौ द्योः समवर्तत पदं भूमेः दिशः श्रोता तथा लोकान् कल्पयन् जलपुर्गेण हविका